मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेमधरः सवीराः श्रीर्वर्चस्वमायुष्यमारोग्यमावीधात् शोभामानं महीयसे धान्यं धनं वशं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सह कुटुम्बयोः श्री श्रीनिवास स्वामिनः परिपूर्णानुग्रहेण क्षेमस्थैर्य धैर्य वीर्य विजयाभयायुरारोग्य ऐश्वर्याभिवृद्धिरस्तु तथास्तु नित्यम् आलयं दिनदिनाभिवृद्धिरस्तु एवं संकल्पितयजमानस्य भक्तजनैः संकल्पित आलयस्य द्वितीय भाग निर्माणेन सकल कार्य दिग्विजयानुकूल्यता फल सिद्धिरस्तु तथास्तु श्री श्रीनिवास स्वामिनः नित्यं कल्याण महोत्सवांगत्वेन नित्यं कल्याण महोत्सवेन आलयस्य द्वितीय भागेन आलयं दिनदिनाभिवृद्धिरस्तु तथास्तु सत्याः सन्तु यजमानस्य कामाः रोचनो रोचमानः शोभन शोभमानः कल्याणः शुभगुं शुभम् जय बोल श्रीनिवास भगवान